ॐ श्रीपितृदेवाय नमः। अथ श्री स्वधास्तोत्रम्। ब्रह्मोवाच। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षड् प्रशस्ताश्च कर्मिणां। पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी। धृतो रसि स्वधात्मानां कृतां तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापात् गोलोका विश्वमागता। कृष्णा श्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रियां। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ति रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूत्वहनिकामिनी। पवित्ररूपा परमा देवा देर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीला विधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येव मुक्ता स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा सावविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्रापययुस्ते च पितरश्च च प्रहर्षिता। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षड् प्रशस्ताश्च कर्मिणां। पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी। धृतो रसि स्वधात्मानां कृतां तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापात् गोलोका विश्वमागता। कृष्णा श्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रियां। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ति रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूत्वहनिकामिनी। पवित्ररूपा परमा देवा देर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीला विधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येव मुक्ता स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा सावविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्रापययुस्ते च पितरश्च च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिः तवे। सम्प्रीतै द्विजातीनां गृहीणां वृद्धिः तवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षड् प्रशस्ताश्च कर्मिणां। पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानां कृतां तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापात् गोलोका विश्वमागता। कृष्णा श्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रियां। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ति रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूत्वहनिकामिनी। पवित्ररूपा परमा देवा देर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीला विधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येव मुक्ता स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा सावविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्रापययुस्ते च पितरश्च च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेत् श्राद्धशतान्नां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिः तवे। सम्प्रीतै द्विजातीनां गृहीणां वृद्धिः तवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड् प्रशस्ताश्च कर्मिणां। पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी धृतो रसि स्वधात्मानां कृतां तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापात् गोलोका विश्वमागता कृष्णा श्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रियां। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ति रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद् विश्वमागता कृष्णालिङ्गनपुण्येन सम्भूत्वहनिकामिनी। पवित्ररूपा परमा देवा देर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीला विधा गोपी पुरासीद्राधिका सखी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद् विश्वमागता कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्ता स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा सावविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्रापययुस्ते च पितरश्च च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिः तवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिः तवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड् प्रशस्ताश्च कर्मिणां। पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी धृतो रसि स्वधात्मानां कृतां तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापात् गोलोका विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रियां। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ती रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूत्वहनिकामिनी। पवित्ररूपा परमा देवा देर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीला विधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्धं पुरा चैवेश्वरेच्छया। इत्येवमुक्ता स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा सावविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्रापययुस्ते च पितरश्च च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षड् प्रशस्ताश्च कर्मिणां। पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी। धृतो रसि स्वधात्मानां कृतां तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापात् गोलोका विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रियां। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ती रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा साराधया पुरा। तस्याः शापेन साध्वस्ता गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूत्वहनिकामिनी पवित्ररूपा परमा देवा देर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीला विधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्ता स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा सावविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्रापययुस्ते च पितरश्च च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षड् प्रशस्ताश्च कर्मिणां। पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी। धृतो रसि स्वधात्मानां कृतां तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापात् गोलोका विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन शत्रूणां स्वामिनां प्रियां। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ती रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा साराधया पुरा। तस्याः शापेन साध्वस्ता गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूत्वहनिकामिनी। पवित्ररूपा परमा देवा देर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीलाभिधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकात् विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्ता स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा सावविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्रापययुस्ते च पितरश्च च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षड् प्रशस्ताश्च कर्मिणां। पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी। धृतो रसि स्वधात्मानां कृतां तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापात् गोलोका विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन शत्रूणां स्वामिनां प्रियां। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ति रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकात् विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूत्वहनिकामिनी। पवित्ररूपा परमा देवा देर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीलाभिधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकात् विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा। प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्ता स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा सावविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्रापययुस्ते च पितरश्च च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट् प्रशस्ताश्च कर्मिणां। पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी। धृतो रसि स्वधात्मानां कृतां तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापात् गोलोका विश्वमागता। कृष्णा श्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन शत्रूणां स्वामिनां प्रियां। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ति रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूत्वहनिकामिनी। पवित्ररूपा परमा देवा देर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीला विधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्ता स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा सावविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननाम्। तां सम्प्रापययुस्ते च पितरश्च च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षड् प्रशस्ताश्च कर्मिणाम्। पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी। धृतो रसि स्वधात्मानां कृतां तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापात् गोलोका विश्वमागता। कृष्णा श्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन शत्रूणां स्वामिनां प्रियां। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूत्वहनिकामिनी। पवित्ररूपा परमा देवा देर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीला विधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येव मुक्ता स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा सावविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्रापययुस्ते च पितरश्च च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो। वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षड् प्रशस्ताश्च कर्मिणां। पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानां कृतां तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापात् गोलोका विश्वमागता। कृष्णा श्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रियां। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ति रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूत्वहनिकामिनी। पवित्ररूपा परमा देवा देर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीला विधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्ता स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा सावविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्रापययुस्ते च पितरश्च च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्।